ओम नमो अरिहते भगवते श्रीमती पार्श्वतीतंग्रहाय द्वादश गण परिवेष्टाय शुक्ल ध्यान पवित्र सर्वज्ञ शम्भि सिद्धावताय परमात्मने परम सुखाय त्रिलोक महिव्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीर्याय त्रिलोक संग्रहाय सत्य ज्ञान सत्य ब्रह्मणे त्रिनंद फणा ऋषि याय श्राव श्राप प्रमुख संग उपसर्ग नसनाय गादि कर्म नसनाय गादि कर्म रतम अति कामम रति कामम वेताल सबनिवयम श्रीवेदनीयम श्रीमोहिनीयम मम चक्रे विक्रम तेजोबलेश्वरी शांति कुरु सर्वजनानंदनम सर्व भव्यानंदनम सर्वगोकुलानंदनम मस्तु कुलभद्र धान्य धान्यम चंद्र प्रभवांस पूजमल निनाथ वर्धमान पुष्पदान शीतल मनुष्य बुधनान नमिनाथ पार्श्वदेव्यो नमः। श्री शांतेस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु सर्वेषां पुष्ट्यस्तु तुष्ट्यस्तु। सनाथ शांति कराय सर्व पाप प्रणाशन है सर्व विघ्न विनाशन है सर्व रोग मृत्यु विनाशन है सर्व पराकृत शत्रु विनाशन है सर्व छाम डामर विनाशन है। ओम राम ह्रीं रम रः अस्य औषा नमः। सर्व देश चतुर्विंशति तथा विश्वस्त देव शांतिधारा कार्यकर्ता परिवार से श्रीमान संदीप जैन जी, श्रीमान गौरव जैन जी, रजनी जैन जी, मेरू जैन जी, सुनप्राण वासना सा परिवार से अभिषेक जैन जी, मवी वारण वासन सा परिवार से सविता जी, ममता जी, रिंकी जी, अच्छा जी समस्त ज्ञानधन गुरुकुल परिवार से समस्त संस्थान वेदन परिवार से व्याधिम दिनंतो व्याधिम दिनंतो व्याधिम दिनंतो सर्व शांति कुरु कुरु तिष्ठि कुरु कुरु पुष्टि कुरु कुरु वसट स्वाहा स्वाहा स्वाहा। शांति शिर कृत जिनेश्वर शासिनानां शांति निरंतर तपो विवाहितानां शांति कसाय जय जुम्बदिवयवानां शांति स्वाहो महिमानं भगतानां संपूजिकानां प्रतिपालकानां यतेन्द्रिशामन तपोधनानां देशैचिराशि पुरसराज्ञा करोतु शान्ति भगवजिने।